नमः सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम् अद्यारभ्य मौखिकाभ्यासं कुर्मः। पूर्णम् एतावता यद्यदधीतं यथा मया पूर्वमेव उद्घोषितं, ये कर्तुमिच्छन्ति कण्ठस्थीकृत्य वक्तुमिच्छन्ति अथवा पारायणं कर्तुमिच्छन्ति मह्यम् ईमेल् प्रेषयन्तु। यथावसरम् अवकाशं कल्पयितुं प्रयते। अद्य अखिला भगिनी। महोदय, नमः सर्वेभ्यः। अस्ति महोदय। माहेश्वरसूत्राणि अ इ उ न् ऋ ल इक् ए ओं इक् इति मास्तु भगिनि, अ इ उण् ऋलक् इत्येव। तत्तु तमिळ् भाषायाः शैली यत्र इण् इक् इत्यादि उच्यते, संस्कृते तु केवलं ण क इत्येव उच्चारणीयम्। अ इ उन् ऋ ल ए ओं ऐ औ ह य व रट् लन् ञ जभै घ ढ दश् जब गड दश् ख फ छ ठ त छठतौ कपै श श सर् हल् इति माहेश्वरसूत्राणि। स्थानयत्न विवेकः अकुह विसर्जनीयानां कण्ठः इचुयशानां तालु ऋटुरषाणां मूर्धा लुतुलसानां दन्ताः उपूपद्मानीयानां ओष्ठौ ञामाङाणानां नासिका च ये दैतोः कण्ठतालु ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिकानुस्वारस्य यत्नः द्विधा आभ्यन्तरः बाह्यश्च आभ्यन्तरप्रयत्नः पञ्चधा स्पृष्ट ईषत् स्पृष्ट ईषद् विवृत विवृत संवृत भेदात् तत्र स्पृष्टं प्रयत्नं स्पर्शाणाम् ईषत् स्पृष्टम् अन्तस्थानाम् ईषद् विवृतम् ऊष्मणाम् विवृतं स्वराणाम् ह्रस्वस्य वर्णस्य प्रयोगे संवृतम् प्रक्रियादशायां तु विवृतम् एव बाह्यप्रयत्नस्तु एकादशधा विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितश्चेति खरः विवारः श्वासः अघोषाश्च हषः संवारः नादः घोषाश्च क्षम्यतां महोदय संवाराः नादाः घोषाश्च वर्गाणां प्रथम तृतीय पञ्चमाः यनश्च अल्पप्राणाः वर्गाणां द्वितीय चतुर्थौशलश्च महाप्राणाः कादयो मावसानाः स्पर्शाः यणः अन्तस्थाः शलः ऊष्माणः अचस्वराः खः इति कखाभ्यां प्राक् अर्थविसर्गः सदृशजिह्वामूलीयः अः इति पफाभ्यां प्राक् अर्धविसर्गः सदृश उपद्मानीयः अह इत्यचः परौ अनुस्वारविसर्गौ इको यणचि यचो यवायावः एचो यवायावः वान्तो इप्रत्यये धातोस्तन्निमित्तस्यैव क्षय्यजय्यौ शक्यार्थे क्रय्यस्तदर्थे भय्यप्रवय्ये च छन्दसि एकः पूर्वपरयोः अन्तादिवच्च शत्वतुकोरसिद्धः आद्गुणः वृद्धिरेचि
एतद्यूत्सु आटश्च उपसर्गाद्धृति धातौ वासुप्यापि शलेः औतोंशसोः एङि पररूपम् ओमाङ्गोश्च उस्य पदान्तात् अतो गुणे अव्यक्तानुकरणस्यात इतौ नाम्रेडितस्यान्त्यस्य तु वा नित्यमाम्रेडिते डाचि अकः सवर्णे दीर्घः प्रथमयोः पूर्वसवर्णः तस्माच्छसो नपुंसि नादिचि नः पुंसि तस्माच्छसो नः पुंसि नादिचि दीर्घाजसि च वा छन्दसि अमि पूर्वः सम्प्रसारणाच्च येङ्गः पदान्तादति ञसि ञसोश्च ऋत उत् क्यत्यात् परस्य अतोरोरप्लुतादप्लुते हसि च वृद्धिरादैच् अदेङ्गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके नीति च दीदिवे वीटाम् हलोऽनन्तराः संयोगः मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाञ्झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपादयेका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उङः उङ् ईदूतौ च सप्तम्यर्थे दाधा क्वदाप् आद्यन्तवदेकस्मिन् स्तोश्चुनाश्चुः ष्ठुनाष्टुः न पदान्ताट्टोरणाम् तोषि शात् यरोनुनासिकेऽनुनासिको वा अचोरहाभ्याम् द्वे अनचि च नादिन्याक्रोशे पुत्रस्य शरोचि त्रिप्रभृतिशाकटायनस्य सर्वत्र शाकल्यस्य दीर्घादाचार्याणाम् झलाम् झषि अभ्यासे चर्च खरी च वावसाने अनो अप्रगृह्यस्यानुनासिकः अनुस्वारस्य ययि परसवर्णः वा पदान्तस्य तोर्लि उदस्तास्तम्भो पूर्वस्य झयोऽन्यतरस्याम् षष्ठोटि हलो यमाम् यमी लोपः झरो झरि सवर्णे उदातादनुदातस्य स्वरितः नोदातस्वरितादोदयम् अगार्ग्यकाश्यपगालवानाम् नोदात्तस्वरितोदयम् उदातात्स्वरितोदयम् अगार्ग्यकाश्यपगालवानाम् नोदात्तस्वरितोदयम् नोदात् क्षम्यतां महोदय नोदातस्वरितोदयम् अगार्ग्यकाश्यपगालवानाम् मतुवसोरु सम्बुद्धौ छन्दसि अत्रानुनासिकपूर्वस्य तु वा आतोटि नित्यम् अनुनासिकात् परोऽनुस्वारः समस्सुटि पुमः कय्यम् परे नश्चव्यप्रशान् उभयतक्षु दीर्घादटि समानपादे नृणुपे स्वतवान् पायौ कानाम्रेडिते ढोढे लोपः रोरि खरवसानयोर्विसर्जनीयः रो सुपि भो भगो अघो अपूर्वस्य योषि व्योर्लघुप्रयत्नतरः शाकटायनस्य लोपः शाकल्यस्य ओतोगार्ग्यस्य ऊङि च पदे हलि सर्वेषाम् मोनुस्वारः नश्चापदान्तस्य झलि मोराजि समः क्वौ हेमपरे वा न परे नः नो कुक्तुक्षरी दह्सि दुट् नश्च शीतुक् ङमोह्रस्वादचिङमु नित्यम् मयउङ् नित्यम् मयउङो वो वा
विसर्जनीयस्य सः षत्परे विसर्जनीयः वा शरी कुप्वो कः पौच सोपदादौ इनः शः नमस्पुरस्सोर्गत्योः इदुदुपधस्य च प्रत्ययस्य। सम्यक्, बहु उत्तमं, सम्यक्, गुरुभ्यो नमः। धन्यवादः महोदय। उत्तमं, सम्यक्। कृपया सर्वेपि मौखिकाभ्यासस्य अभ्यासं कुर्वन्तु। एतावता न कृतं चेदपि इतः परं वा तत्र तेषां कण्ठस्थीकरणे प्रयत्नं कुर्वन्तु, यतोहि अग्रे इदमेव महते उपयोगाय भवति। इदानीं न ज्ञायते, किन्तु यथा यथा व्याकरणे अग्रे गच्छामः तदा अन्यत् सर्वं त्यक्त्वा अष्टाध्याय्याः सूत्राणि एव अस्माभिः आलम्बनीयानि। सूत्राणाम् अवगमनार्थं वृत्तिः, व्याख्यानम् इत्यादि सर्वं भवति, किन्तु तत्र मूलशिला फौण्डेशन् इति यदुच्यते तत्तु सूत्राणि एव। तत्रापि सूत्रक्रमः, क्रमशः सूत्राणि यदि मुखे सन्ति तर्हि अत्यन्तं सरलरीत्या अस्माभिरेव विषयाः ज्ञातुं शक्यन्ते, स्मर्तुं शक्यन्ते। अतः अत्यन्तं मुख्यं, यथा केनचित् तत्र गणे उक्तं 10 निमेषाः एव अपेक्ष्यन्ते, तदधिकं नापेक्ष्यते। प्रतिदिनम् एकवारं श्रूयते, एकवारं पठ्यते चेदपि पक्षे वा मासे वा कण्ठस्थं भविष्यति। अतः सर्वैः इदं करणीयमेव इति पौनः पुन्येन उच्यते। अग्रे गच्छामः। हल्सन्धिप्रकरणस्य अन्तिमः भागः अस्माभिः अधीयमानः अस्ति, यत्र ऋत्वं तत्सम्बद्धानि कार्याणि इति अस्माभिः दृष्टम्। अस्मिन् प्रकरणे बहूनि सूत्राणि अधीयन्ते, तत्र सर्वत्रापि समाना रीतिः भविष्यति। सर्वं गतं। संस्कर्ता इत्यत्र कथं सन्धिः भवति इति गतवर्गे वयं दृष्टवन्तः। तत्र सम् इति उपसर्गः कृ धातोः रूपं कर्ता इति। तत्र सम् कृ इति स्थिते सम्परिभ्यां करोतौ भूषणे इति सूत्रेण तत्र कृ धातोः सुट् इति आगमः भवति। सकारः आगमः संस्कर्ता इत्यस्ति। तत्र अस्यां स्थितौ समस्सुटि इति सूत्रेण मकारस्य सम् इति उपसर्गस्य सुटिपरे ऋत्वं विधीयते। मतुवसो रुसम्बुद्धौ छन्दसि इति अधिकारः अस्ति, अतः रु इति अस्मिन् प्रकरणे ऋत्वं विधीयते। अलोन्त्यस्य इत्यनेन अन्त्यस्य मकारस्य ऋत्वं भवति, तदा स ऋ स्कर्ता इति। तत्र इदानीं सूत्रद्वयं प्रवर्तते। अत्रानुनासिकः पूर्वस्य तु वा इत्यनेन अत्र ऋप्रकरणे रोः पूर्वस्य अनुनासिकः भवति, विकल्पेन भवति इति उच्यते। अनुनासिकात् परोनुस्वारः अनुनासिकं विहाय यत्र अनुनासिकः नास्ति, अनुनासिकः विकल्पेन भवति, यत्र अनुनासिकः नास्ति तदा तु पूर्वस्मात् परः, तत्र रोः पूर्वत्र अनुस्वार आगमः भवति इत्युच्यते। एवञ्च अत्र अनुनासिकस्य एकं रूपं भवति, अनुस्वारस्य अपरं रूपं भवति। तयोः कृतयोः अग्रे यः रेफः आसीत् तस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्जनीयः आदेशः भवति। खरि अवसाने च परे पदान्तस्य रेफस्य विसर्गः भवति। अतः ऋ उभयत्र उभयोः पक्षयोः रेफस्य स्थाने विसर्गः भवति। ततः सम्पुङ्कानां सोवक्तव्यः इति वार्तिकमस्ति। तेन वार्तिकेन समः यः विसर्गः
तस्य सकारादेशः भवति। एवञ्च संस्कर्ता संस्कर्ता इति अनुनासिकेन द्विसकारेण सह एकं रूपम्, अनुस्वारेण सकारद्वयेन एकं रूपम् इति सिद्ध्यति। सूत्रवार्तिकयोः बलेन इदमेव सिद्ध्यति। तत्र अग्रे समस्सुटि इति सूत्रे भाष्ये समो वा लोपमेके इति भाष्यकारेण उच्यते। केषाञ्चिदाचार्याणां मते सम् इत्यस्य सुटिपरे लोपः भवति। अत्रापि अलोन्त्यस्य इत्यनेन अन्त्यस्य मकारस्य लोपः संस्कर्ता। अत्र वस्तुतः ऋत्वं न कृतम्। अयं प्रश्नः गतवर्गेऽपि पृष्टः, वर्गानन्तरमपि बहुभिः पुनः पुनः पृष्टः। पुनः वदामि, सत्यम् अत्र ऋत्वं नास्ति। तथापि ऋप्रकरणे एव अन्तर्गतं भवति इदं कार्यम् इत्यतः ऋत्वस्य अभावे अपि अनुनासिकः अनुस्वारः क्रियते। अत्रानुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः इत्यनेन अनुनासिकः अनुस्वारः क्रियते। इदं सर्वदा स्मर्तव्यं। प्रयोगशरणाः वैयाकरणाः। प्रयोगः यथा अस्ति तस्य साधनार्थं शास्त्रं प्रवृत्तमस्ति। अतः अत्र वस्तुतः एकसकारकं रूपं यद् दृश्यते तस्य साधनार्थमेव प्रवृत्तं। तत्र तु अनुस्वारः अनुनासिकः दृश्यते। अतः ऋक्प्रकरणे इदं वाक्यम् अस्ति इति अन्तर्भाव्य अत्र अनुनासिकः इति पाणिनिना उक्तम्। अतः प्रकरणे 99% प्रकरणे ऋत्वमेव विधीयते। कदाचित् तु अन्यत् किमपि कार्यं भवति चेदपि तत्र अनुनासिकः अनुस्वारः क्रियते प्रयोगम् आश्रित्य। एवञ्च संस्कर्ता संस्कर्ता इति अनुनासिकः एकसकारः अनुस्वारः एकसकारः इत्येवं चतुर्धा रूपाणि सम्भवन्ति इति इदानीं जानीमः। अत्र द्वित्वादिकम् आश्रित्य इतोपि अधिकानि रूपाणि सम्भवन्ति, किन्तु लघुकौमुदी स्तरे तु नापेक्ष्यते। इदमेव नास्ति लघुकौमुद्याम्, अधिकम् अस्माभिः ज्ञातमस्ति। इतोप्यग्रे अस्मिन् स्तरे चिन्तनीयं नास्ति। अतः संस्कर्ता इत्यत्र कः सन्धिः, कति साधुरूपाणि इति चेत् 4 रूपाणि इति ज्ञायते चेत् अलं भवति। इदानीम् अग्रे गच्छामः। अद्यापि ऋत्वप्रकरणे एव अन्यानि कानिचन सूत्राणि पश्यामः। तत्र एकं सूत्रम् अत्यन्तं मुख्यम् इत्युक्ते प्रयोगदृष्ट्या बहुत्र तस्य प्रयोगः दृश्यते इत्यतः मुख्यं भवति। ततः पूर्वम् इदं सूत्रं पुमःखय्यं परे इति। तत्रैव समस्सुटि इत्यनन्तरं भवति पुमःखय्यं परे इति। मतुवसो रु सम्बुद्धौ इत्यतः रु इति अनुवर्तते। अनुनासिकः अनुस्वारः इत्यादि सर्वम् अस्मिन् अपि प्रकरणे प्रवर्तते। पुमः खयि अम्परे इति छेदः परविभागः। पुमः इति षष्ठी, यथा समः इत्यत्र सम् इत्यस्य षष्ठी, एवं पुमः इत्यत्र पुम् इत्यस्य षष्ठी। पुम् शब्दस्य खयि परे, खय् इति प्रत्याहारः तस्मिन् परे। कीदृशे खयि? अम्परे खयि। अस्य अर्थम् अग्रे पश्यामः। रुः इत्यनेन रु भवति, ऋत्वं भवति इति आदेशः अनुवर्तते। अम्परे खयि पुमः रुः। खयि खप छठथ चटत कप वर्गाणां प्रथमद्वितीय वर्णौ खै इत्यनेन निर्दिश्येते। अम् इति तु प्रत्याहारः पुनः अकारादारभ्य अच् वर्णाः हयवरट् लण् ञमङणनम् यवरल अनुनासिकाः सर्वेपि अम् प्रत्याहारे अन्तर्भवन्ति। अम्परे खयि, खै वर्णः अस्ति, खै वर्णात् परतः अम् वर्णः अस्ति इत्यर्थः। पुमः पुं शब्दस्य वस्तुतः तत्र पुंस् इति
सकारान्तः शब्दः भवति। पुमान् पुमांसौ पुमांसः इति रूपाणि तत्र शब्दं पश्यामः चेत् तत्र पुंस् इति भवति प्रातिपदिकं पुमस् इति भवति। तत्र संयोगान्तस्य लोपः इत्यनेन बहुषु स्थलेषु यत्र यत्र पदसंज्ञा भवति अर्थात् समासः भवति चेत् अथवा अन्यत्र पदसंज्ञा अस्ति चेत् सकारस्य लोपः भवति। सकारस्य लोपे कृते पुम् इति अवशिष्यते। एतदेव अत्र निर्दिश्यते पुम् इति। संयोगान्तस्य लोपः इति पूर्वमेव अष्टमाध्यायस्य द्वितीयपादे एव सकारस्य लोपः भवति। सकारलोपे कृते पुम् इति शिष्यते। तस्य ऋत्वं भवति इति सूत्रस्य अर्थः। रुः ऋत्वम् अस्य विषये तु गतवर्गे ज्ञातवन्तः। रु इत्यत्र रेफः आदेशः, तत्र उकारः अनुनासिकः इत्संज्ञां प्राप्नोति, ऋत्वम् इति व्यवहारः। अतः पुं शब्दस्य मकारः, पुं शब्दः मकारस्य स्थाने अलोन्त्यस्य इत्यनेन अम्परे खयि अर्थात् खै वर्णः ततः परम् अम् वर्णः अस्ति चेत्, सो अम्परे खयि किं भवति? अस्य मकारस्य रुः ऋत्वं भवति। उदाहरणं पश्यामः। पुं कोकिलः इत्यस्ति। पुमान् कोकिलः इति विग्रहः। तत्र पुंस् इति प्रातिपदिकं कोकिल इति भवति। तत्र सकारस्य लोपे कृते पुं कोकिलः इत्यस्ति। तत्र पुं शब्दस्य मकारः अस्ति। अग्रे ककारः खै वर्णः, ततोप्यग्रे ओकारः अम् वर्णः। अम्परे खयि पुमः ऋत्वं भवति इत्यनेन मकारस्य स्थाने पु ऋ कोकिलः इति भवति। अयमेव रुः। ओकारपरक ककारे परे, सो अम्परे खयि पुमः रुः भवति। पुमः खय्यं परे इति सूत्रेण पुर् कोकिलः इति जायते। अग्रे तु पुर् कोकिलः, अग्रे यथा संस्कर्ता इत्यत्र कृतम्, अत्रापि ऋत्वे कृते झटिति अत्रानुनासिकः पूर्वस्य तु वा इत्यनेन रोः पूर्वस्य उकारस्य अनुनासिकः भवति। पु ऋ कोकिलः। य अनुनासिकः वैकल्पिकः, अनुनासिकः न क्रियते चेत् तत्र स्थाने अनुनासिकात् परोनुस्वारः इत्यनेन अनुस्वारागमः भवति। पुंऋ कोकिलः इति भवति। ततः उभयत्र पुनः रेफः अस्ति पदान्ते। अग्रे खर् वर्णः अस्ति, अतः खरवसानयोर्विसर्जनीयः इत्यनेन रेफस्य स्थाने विसर्गः भवति। पुंः कोकिलः पुंः कोकिलः इति रूपद्वयं भवति। अत्रापि सम्पुंकानां सोवक्तव्यः इति समानं वार्तिकमस्ति। पुं शब्दस्य अपि विसर्गः यः अस्ति खरिपरे तस्य सकारादेशः भवति। पुंस्कोकिलः पुंस्कोकिलः इति रूपद्वयं भवति। एकम् अनुस्वारयुक्तम्, अपरम् अनुनासिकयुक्तम्। पुंस्कोकिलः पुंस्कोकिलः। पु इत्यत्र अनुनासिकः उकारः, पुं इत्यत्र अनुस्वारः भवति। बहूनि पदानि भवन्ति एतादृशानि, पुंस्त्वं पुंस्त्वम् इत्यादि। अग्रे खै वर्णः अस्ति चेत्, खै इत्युक्ते वर्गस्य प्रथम अथवा द्वितीय वर्णः। पुंस्पुत्रः पुंस्पुत्रः इत्यादि सर्वत्रापि अनेन क्रमेण रूपद्वयं सिद्ध्यति। केचन प्रश्नाः सन्ति। हकारः योजनीयः, सत्यं तत्र स्लैड् मध्ये अम् प्रत्याहारे हकारः
अनवधानात् त्यक्तः योजयितुं शक्यते। प्रायः रूपाणि न भवन्ति किन्तु भवति। मोनुस्वारः डस् नाट् वर्क् फार् पुंकोकिलः। किमर्थं? कारणमपि भवद्भिः ज्ञातमेव। वस्तुतः तत्रापि पूर्वमपि संस्कर्ता इत्यत्रापि सः प्रश्नः भवति, मोनुस्वारः इति कुतो न भवति इति। पुं कोकिलः इति स्थिते मोनुस्वारः इत्यनेन अनुस्वारः कर्तुं शक्यते वा इति प्रश्नः। किम् उत्तरं? पदान्तः अपेक्ष्यते। इदं पदान्तमेव, पुम् इति पदान्तमेव। अत्रापि पदान्तत्वम् अपेक्ष्यते। खरवसानयोर्विसर्जनीयः इत्यत्र पदान्तत्वम् अपेक्ष्यते। पुम् इत्यत्र पदत्वम् अस्ति। हलिपरे हल्परकत्वम् अपि अस्ति किल, पदान्तत्वम् अस्ति, हलिपरे अस्ति। सत्यम्। असिद्धं त्रिपादी इत्युक्ते पूर्वत्र असिद्धं मोनुस्वारः, तदर्थमेव अधुना एव मौखिकाभ्यासः कृतः। कुत्र अस्ति? अग्रे अस्ति। इतः अग्रे अस्मिन्नेव क्रमे अस्ति किल। 8-3-23 मोनुस्वारः नश्चापदान्तस्य झलि इति 23-24। इदं तु अष्टमाध्यायस्य तृतीयपादे षष्ठं सूत्रम्। अनुस्वारस्य असिद्धत्वं भवति अत्र। अत एव तत्र अनुस्वारं बाधित्वा अनुस्वारः न भवेत् इति ततः पूर्वमेव अत्र ऋत्वं कृत्वा अन्यानि रूपाणि साध्यन्ते। अत्र अपरः प्रश्नः अस्ति, अनुनासिकात् परोनुस्वारः इति विकल्पः वा नित्यं वा इति। तत्तु नित्यमेव, किन्तु यत्र अनुनासिकः न भवति तत्रैव अनुस्वारः इति सूत्रेण उच्यते स्पष्टमेव। अनुनासिकात् परोनुस्वारः इति सूत्रस्य अर्थः अनुनासिकं विहाय रोः पूर्वस्मात् परः। यत्र अनुनासिकः न भवति तत्र नित्यम् अनुस्वारः भवति। अनुनासिकः विकल्पः, अनुनासिकस्य अभावे अनुस्वारः भवति इत्यर्थः। How to pronounce punh with an anuswara? Punh, pum bhavati, but remember all these intermediate forms need not be pronounceable. तत्र तदर्थमेव तत्र सन्धिकार्यं झटिति भवति इत्यतः वस्तुतः रूपं तु सकारयुक्तमेव। तत्र पूर्वतनरूपाणाम् उच्चारणं विशिष्य अत्र पुंः पुंः इत्यत्र किञ्चित् क्लेशः एव, किन्तु अन्तिमरूपे तु न श्रूयते। अत्र उच्चारणं तु सम्भवति, अनुस्वारः झटिति विसर्गः। Is the final word pumskokila not seen by 3-3-23? It may be seen, but then monuswaraha cannot act. There is no makara here. So whatever monuswara sees this as, monuswara does see this as a samastapada. It also knows that the makara has already been converted to rutva and other things are happened. There is no makara for monuswaraha to act. Okay. अन्यः प्रश्नः, खै नास्ति चेत् किं भवति? पुन्दासः इति अस्ति। उत्तमः एव प्रश्नः, अत्र लघुकौमुद्यां न स्वीक्रियते। खै परे एव अत्र किं भवति? ऋत्वं भवति, अनन्तरं तत्र अग्रे कार्याणि भवन्ति। यदि खै वर्णः नास्ति, पुमान् दासः इत्यस्ति, तत्र तु मोनुस्वारः इत्यनेन अनुस्वारः भवति, वापदान्तस्य इत्यनेन परसवर्णः पुन्दासः इत्येव भवति। एवमेव खै वर्णः अस्ति, अग्रे अम् वर्णः नास्ति चेत् पुंक्षीरम् इति उदाहरणं दीयते।
सिद्धान्तकौमुद्यां क्षीरम् इति पदे तत्र किं कः अर्थः इति चिन्तनीयं। पुंसः क्षीरं, सो द मिल्क ऑफ अ मेल इति अर्थः। तत् संभवति वा न संभवति वा, हाइपोथेटिकल वा, तत् सर्वं भिन्नं। शब्दप्रमाणकाः वयं न तु अर्थप्रमाणकाः इत्यस्ति। सो फॉर वैयाकरणास् ओन्ली द शब्द मैटर्स, डज नॉट मैटर व्हाट इज द मीनिंग। बट पदम् अस्ति पुंक्षीरम् इति। पुंसः क्षीरम् इति समासः वक्तव्यः। द मिल्क ऑफ अ मेल, which is something either hypothetical or non-existent or very rare, whatever you take it. So tatra pum kshiram, tatra kimasti kakarah asti, अग्रे षकारः अस्ति। षकारः अं वर्णः न, अतः अम्परे खयि इति नास्ति। तर्हि अत्र ऋत्वादिकं न भवति। किं भवति? मोनुस्वारः इत्यनेन अनुस्वारः भवति। अग्रे परसवर्णः विकल्पेन भवति। पुंक्षीरं पुंक्षीरम् इति अनुस्वारः परसवर्णः भवति। यत्र ऋत्वस्य प्रसक्तिः नास्ति तत्र अग्रे अनुस्वारः परसवर्णः भवत्येव। पुंस्कोकिलः इत्यत्र किं कः अर्थः? अ मेल् कुक्कु। कोकिलः इति जातिवाचकः शब्दः, कुक्कु इत्यर्थः। तत्र विशिष्य मेल् इति वक्तुं, तत्र कोकिलः कोकिला इति अस्ति, स्त्रीलिङ्गे कोकिला कोकिलः इति, तत्तु सत्यं। किन्तु जातौ अपि कोकिल शब्दः उपयुज्यते। when you don't have a vivaksha of a specific gender, you just say कोकिलः। तत्र तु विशिष्य मेल् कुक्कु इति यदा वक्तव्यं तदा पुंस्कोकिलः इत्युच्यते। अत्र कुप्पोः कः पौच इति न भवति वा इति प्रश्नः। सूत्रं न दृष्टं किन्तु जिह्वामूलीयः। इदं वार्तिकम् अपवादः। सो सम्पुङ्कानां स्ववक्तव्यः is an अपवाद to all other things that can happen. अत्र वस्तुतः यदि इदं वार्तिकं नास्ति तर्हि अत्र जिह्वामूलीयः अथवा विसर्गः भवति, किन्तु अनेन वार्तिकेन तत्र सकारादेशः भवति। अग्रे गच्छामः। अस्मिन् ऋत्वप्रकरणे अत्यन्तं मुख्यं सूत्रम् इदं नश्चव्यप्रशान् इति, यतोहि प्रयोगे बहुधा दृश्यते। अत्यन्तं सामान्यतः सर्वत्र दृश्यते इदं सूत्रं, यतोहि नित्यसूत्रमस्ति। यू केनाट् एस्केप इट, इट इज अ कंपल्सरी सूत्र। अतः ज्ञातव्यमेव। नः छवि अप्रशान् इति पदविभागः। पुमःखय्यंपरे इत्यतः अंपरे इति अनुवर्तते, रुः इत्यपि अनुवर्तते। नः नकारस्य तत्र पदाधिकारः सर्वत्र चलति इति स्मर्तव्यम्, अतः नकारान्तस्य पदस्य इति भवति। अंपरे छवि, पूर्वं खयि इति आसीत्। खयि इत्यत्र ख फ छ ठ थ च ट त कपै इति सर्वेषां वर्गाणां प्रथमद्वितीयाः भवन्ति। छव् इत्यत्र तु छ ठ थ च ट त त्रयाणां वर्गाणां प्रथमद्वितीयवर्णाः सन्ति। अंपरे छवि नान्तस्य पदस्य रुः भवति इति सूत्रार्थः। अंपरे छवि नान्तस्य पदस्य रुः, न तु प्रशान् शब्दस्य। अप्रशान् इत्यनेन निषेधः उच्यते। प्रशान् इति किञ्चित् पदमस्ति, तस्य पदस्य न भवति इति तात्पर्यम्। तदिदानीं पार्श्वे स्थापयामः। मूलसूत्रस्य कः अर्थः इति पश्यामः। छव् छ ठ थ च ट त, कवर्गः पवर्गः अत्र नास्ति। ख फ इति पूर्वं भवति, क प इति अग्रे भवति। अतः छव् इत्यनेन एते षड् वर्णाः गृह्यन्ते। अम् अत्रापि हकारः योजनीयः। हयवरल अनुनासिकाः भवन्ति। रुः ऋत्वम्। पदान्ते यत्र नकारः भवति, इदं तु
अत्यन्तं सामान्यतः दृश्यते, वयं जानीमः। द्वितीया विभक्तौ अन्ते भवति, संबोधने नकारान्तानि पदानि बहूनि सन्ति। यत्र कुत्रापि पदान्ते नकारः अस्ति चेत् ततः अग्रे छव् वर्णः अम्परकः। अम् इत्यनेन तु सामान्यतः सर्वे स्वराः सन्ति, अतः स्वरवर्णाः सन्ति चेत् अन्ये केचन व्यञ्जनवर्णाः अपि। सो अम्परे छवि नान्तस्य पदस्य रुः भवति। चक्रिन् त्रायस्व इति उदाहरणं दीयते। चक्रिन् इति संबोधनं, भोश्चक्रिन्, चक्री चक्रिणौ चक्रिणः, हे चक्रिन्, नकारान्तस्य चक्रिन् शब्दस्य संबोधन प्रथमा विभक्तिः, अतः नकारान्तं पदं। हे विष्णो इत्यर्थः। अन्ये अपि चक्रिणः भवितुमर्हन्ति, किन्तु शङ्खी चक्री च नन्दकी, विष्णुः एव चक्री। चक्रिन् त्रायस्व, रक्ष इति पदान्ते नकारः, अग्रे तकारः छव् वर्णः, अग्रे रेफः अम् वर्णः। सो अम्परे छवि नान्तस्य पदस्य रुः इत्यनेन रुत्वं भवति चक्रिर् त्रायस्व। सो चक्रिर् त्रायस्व इति भवति। अत्र सूत्रमस्ति नश्चव्यप्रशान् इति। अग्रे अन्यानि कार्याणि भवन्ति, किन्तु ततः पूर्वं अस्तु, चक्रिर् त्रायस्व इदमपि ऋत्वम् अस्ति, अतः अत्रानुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः इत्यनेन अनुनासिकः अनुस्वारः भवति। रेफः अस्ति, खरवसानयोर्विसर्जनीयः इत्यनेन रेफस्य विसर्गः भवति। चक्रिः त्रायस्व, चक्रिं त्रायस्व इति। अत्र इदानीं पूर्वं किं कृतं, सम्पुङ्कानां स्ववक्तव्यः इति वार्तिकम् अस्माभिः उपयुक्तं। तत्तु सम्पुङ्कान् इति पदत्रयस्य विषये एव भवति। अन्यत्र किं भवति इति ज्ञातव्यं। वस्तुतः अयं विसर्गसन्धिः, किन्तु अत्र प्रसङ्गः अस्ति इत्यतः इदानीमेव उच्यते। ततः पूर्वम् अस्य सूत्रस्य दलकृत्यं क्रियते। अप्रशान् किम्, प्रशान् शब्दस्य विषये इदं सूत्रं न प्रवर्तते। उदाहरणं दीयते, प्रशान् तनोति इति। प्रशान् इति नकारान्तं पदं। वस्तुतः प्रशां शब्दः प्रशान्, प्रशामौ, प्रशामः इति रूपाणि भवन्ति। विशिष्टः शब्दः, बहु प्रसिद्धः इति न। यः अत्यन्तं मनसः शमं करोति सः इत्यर्थः। मुनिः इति वा जितेन्द्रियः इति। अत्र प्रशान् तनोति इत्यत्र नकारान्तं पदमस्ति, अग्रे छव् वर्णः अम् सर्वमपि अस्ति, तथापि प्रशान् शब्दस्य विषये इदं सूत्रं न प्रवर्तते। साक्षात् निषेधः उक्तः अस्ति, नः छवि अप्रशान् इति। अतः प्रशांस्तनोति इति न भवति, प्रशान्तनोति इत्येव रूपं भवति। पदस्य इति किं, नान्तस्य पदस्य एव ऋत्वं भवति। अपदान्ते नकारः अस्ति चेत् तस्य छवि परे, अम्परे छवि ऋत्वं न भवति। हन्ति इति बहु प्रसिद्धम् उदाहरणं। हन् धातुः ति प्रत्ययः। तत्र तु हन् इति नकारान्तम् अस्ति, अग्रे ति इति अम्परे छवि इति अस्ति, तथापि अत्र ऋत्वं न भवति। इदं पदं नास्ति, पदान्ते एव अस्य नश्चव्यप्रशान् इति ऋत्वस्य प्रसक्तिः। अतः पदस्य इति किं, हन्ति, हन् धातोः लट्लकारे हन् ति इति स्थिते पदसंज्ञा नास्ति, अतः ऋत्वं न भवति इति नश्चव्यप्रशान् इति सूत्रस्य दलकृत्यम्। इदानीम् अस्माभिः कुत्र त्यक्तं, खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गः कृतः।
चक्रिः त्रायस्व चक्रिं त्रायस्व इत्यत्र तत्र इदानीं विसर्गस्य विसर्जनीयस्य सः इत्यनेन सकारादेशः भवति। इदमेव सूत्रं विसर्गस्य सकारादेशः अथवा विसर्ग सत्वसन्धिः इत्यादि यदुच्यते. So the sandhi which is commonly known as visarga being replaced by sakara, the sutra is this. Visarjaniyasya saha khari iti anuvartate. Khari pare visarjaniyasya saha syat. Just a moment. खरी इति खरवसानयोर् विसर्जनीयः. So it is the anuvritti is coming from a long way. प्रायः व्याख्यावशात् भवति इति मन्ये. खरी इति अनुवर्तते खरवसानयोर् विसर्जनीयः इत्यतः मण्डूकप्लुति न्यायेन. So it's an interesting concept. So usually what we see is anuvritti comes from immediately previous, right? So mostly, so for a majority of cases anuvritti is taken from the sutras which are immediately before. Okay, but there are some special cases where based on the Vyakhyana, based on the Prayoga, we take the Anuvritti from a far off sutra. That Anuvritti, say this Khar, which is there in Kharavasanayor Visarjaniyaha, it is directly jumping to Visarjaniyasya Saha. It is not coming like sequentially to all the further sutras. Right? So it is jumping from one sutra to some later sutra. In Vyakarana, we term it as Manduka Pluti. Mandukaha, Bhekaha, frog ityarthaha. Tasya plutihi nama jump. So like a frog jumping, anuvrittihi samanyataha kramashaha pratisutram gacchati. So if it starts here, ideal anuvritti is it goes to next sutra and then to next sutra, then to next sutra, etc. But कदाचित किं भवति साक्षात् प्लवनं कृत्वा अग्रे कस्मिंश्चित् सूत्रे अस्य सूत्रस्य अनुवृत्तिः स्वीक्रियते मण्डूकप्लुतिः इति नाम दीयते. So that is again dependent on the व्याख्यानास्. एवञ्च अत्र खरी इति अनुवृत्तिः अस्ति. खरी परे विसर्जनीयस्य सकारादेशः भवति. उदाहरणं पश्यामः. अत्र विसर्गः अस्ति. अग्रे त्रायस्व इत्यत्र तकारः खर्वर्णः. विसर्गस्य खर्वर्णे परे सकारादेशः भवति. चक्रिंस्त्रायस्व इति भवति. अनुस्वारः अस्ति चेदपि विसर्जनीयस्य सः इत्यनेन सकारादेशः भवति. पूर्णां प्रक्रियां पश्यामः चेत् चक्रिन् त्रायस्व. आदौ नश्चव्यप्रशान् इत्यनेन नान्तस्य पदस्य रुः स्यात् अम्परे छवि इति रुत्वं भवति. ततः अत्रानुनासिकः पूर्वस्य तु वा अनुनासिकात् परोनुस्वारः. ततः खरवसानयोर्विसर्जनीयः इत्यनेन रेफस्य पदान्तरेफस्य खरिपरे विसर्जनीयः. ततः विसर्जनीयस्य सः इत्यनेन विसर्गस्य स्थाने सकारादेशः भवति. खरिपरे इत्यनेन इदमपि नित्यसूत्रं. विसर्जनीयस्य सः इति नित्यं सकारः भवति. एवञ्च चक्रिंस्त्रायस्व चक्रिंस्त्रायस्व इति रूपद्वयं सिद्ध्यति.
इदमेव सत्त्वसन्धिः इति नाम्ना उच्यते। तत्र सन्धि पुस्तके अपि दीयते, एवमेव को शिक्षा स्तरे अपि प्रायः अस्ति। सत्त्वसन्धिः इति सामान्यतः व्यवह्रियते। सत्त्वसन्धिः इत्यस्य एकं सूत्रं नास्ति. इट् इस् एक्चुअली नाट् अ सिंगल सन्धि एट ऑल. अयं क्रमः सत्त्वसन्धि इत्युक्ते यत्र नकारान्तं पदम् अग्रे छव् वर्णः अग्रे अम् परे छवि नान्तस्य पदस्य रुः स्यात् इत्यनेन वस्तुतः अत्र रुत्वं भवति, किन्तु यत्र रुत्वं भवति तत्र अनुनासिकः अनुस्वारः भवत्येव। पुनश्च रोः विसर्गः भवति, यतोहि अग्रे छव् वर्णः अस्ति चेत् सः खरि अन्तर्भवति। सर्वदापि खरवसानयोर्विसर्जनीयः इत्यनेन रोः विसर्गः भवति। पुनः अग्रे खर्वर्णः एव अस्ति इत्यतः निश्चयेन विसर्गस्य सकारः भवति. So it is not one karya. Rutva happens by Naschavya Prashan. All the remaining karyas will definitely happen automatically because all their conditions are satisfied. So this combination of karyas. So what happens is, अत्र नकारान्तं पदमासीत्, तत्र पदान्तस्य नकारस्य स्थाने अनुनासिकः सकारः अथवा अनुस्वारः सकारः आदेशः भवति इति प्रारम्भिकस्तरे पाठनार्थम् उच्यते. Right? So directly by Paninian sutras, there is no sandhi called sattva sandhi, and Naschavya Prashan does not give sakaradesha. But what happens is rutva followed by the anunasika, anuswara, visarga and visargasya sakara. So this whole thing is put as a combo sandhi for understanding for basic levels, and that sandhi is called sattva sandhi. So sattva sandhi ityukte नान्तस्य पदस्य रुत्वम् अनुनासिकः आदेशः अथवा अनुस्वारागमः रोः विसर्गः विसर्गस्य सकारः. So this whole process is condensed for ease of understanding. So effectively what we are doing, the nakara at the end of a pada is replaced by anunasika sakara, not sakara as anunasika. I mean an anunasika swara before it followed by sakara, or anuswara followed by sakara. So this is the effective transformation for sattva sandhi. पाणिनीय क्रमेण यदा अस्माभिः क्रियते तदा एतानि सर्वाणि सूत्राणि वक्तव्यानि भवन्ति. बहुत्र भवति, सर्वत्र इत्युक्ते यत्किमपि काव्यं पठामः एतानि सर्वाणि कार्याणि नित्यकार्याणि. अर्थात् अनुनासिकः विकल्पः, किन्तु अनुनासिकः अथवा अनुस्वारः भवति, विसर्गादेशः नित्यः, सकारोऽपि नित्यः, अतः किमपि स्किप् कर्तुं न शक्यते. तान् तान्, सो तान् इति नकारान्तं पदम् अग्रे छव् वर्णः अस्ति, अतः तांस्तान् तांस्तान्. मुनीन् तत्र नकारान्तं पदम् अग्रे छव् वर्णः अम् परकः, सो मुनींस्तत्र मुनींस्तत्र. संहितायां सत्यां सत्त्वसन्धिः नित्यः एव भवति. अतः इदं ज्ञातव्यं, यदा पाणिनीयक्रमेण पठामः एतानि सर्वाणि कार्याणि तत्र सन्ति. अपि च अत्र किं भवति, सत्त्वसन्धेः अनन्तरं श्चुत्वस्य ष्टुत्वस्य प्रसक्तिः भवति. किमर्थं? छव् वर्णः सत्त्वसन्धिः तत्र षट्सु वर्णेषु परेषु भवति. के वर्णाः? तकार थकारौ तत्र भवति, अथवा चकार छकारौ अनयोः परयोः भवति, अथवा तकार ठकारौ. So these are the three contexts in which Naschavya Prashan operates. तत्र तकारः थकारो वा अस्ति चेत् सकारः एव श्रूयते, केवलं सकारादेशः, that is where it stops. किन्तु अग्रे चकारः छकारो वा अस्ति चेत् सत्त्वसन्धेः अनन्तरं सकारस्य श्चुत्वं भवति.
स्तोश्चुनाश्चुः इत्यनेनैव श्चुत्वम्, यतोहि सकारः अस्ति, चकारेण छकारेण वा योगे स्तोश्चुनाश्चुः इत्यनेन श्चुत्वे तत्र षकारः श्रूयते। कान् चित्, कान् इति नकारान्तं पदम्, अग्रे चकारः, तत्र कांश्चित् कांश्चित्। तत्र प्रक्रिया लेखनीया चेत् सर्वं लेखनीयं। नश्चव्यप्रशान् इति ऋत्वम्, अत्रानुनासिकः पूर्वस्य तु वा, अनुनासिकात् परोनुस्वारः, खरवसानयोर्विसर्जनीयः, विसर्जनीयस्य सः स्तोश्चुनाश्चुः। एवं 5 सोपानानि भवन्ति। सत्वसन्धिः तेन सह श्चुत्वम् अस्ति। कांश्चित् कांश्चित्। प्रज्ञावादान् च अवाच्यवादांश किं प्रज्ञावादांश्च भाषसे गतासून् अगतासूंश्च नानुशोचन्ति पंडिताः। अशोच्यान् अन्वशोचंस्त्वं प्रज्ञावादांश्च भाषसे। सो तस्मिन्नेव श्लोके 3 स्थलेषु अवाच्यान् अशोच्यान् अन्वशोचन् त्वम् इत्यत्र अन्वशोचंस्त्वम् इति सत्वसन्धिः भवति। प्रज्ञावादान् च प्रज्ञावादांश्च भाषसे, गतासून् अगतासून् च अगतासूंश्च नानुशोचन्ति पंडिताः। तत्र 3 अपि पादेषु इदं दृश्यते। सत्वसन्धिः तेन सह अत्र श्चुत्वम् अपि अस्ति। सर्वान् छित्त्वा इत्यस्ति चेत् सर्वांश्छित्त्वा सर्वांश्छित्त्वा भवति। बहूनि उदाहरणानि लभ्यन्ते सत्वसन्धेः। एवमेव टकारः ठकारो वा अस्ति चेत् तत्र ष्टुनाष्टुः इत्यनेन सकारस्य ष्टुत्वं भवति। अतः मूर्धन्यषकारः तत्र श्रूयते। तान् टीकते, तांष्टीकते, तांष्टीकते। कुर्वन् ठङ्कारं, कुर्वंष्ठङ्कारं, कुर्वंष्ठङ्कारम् इत्यादि। एवञ्च अयं सन्धिः अत्यन्तं मुख्यः प्रयोगदृष्ट्या अपि सर्वत्र दृश्यते। Okay. कांश्चन, सत्यं बहूनि पदानि सन्ति. If you look at it, there are like you will find lots and lots of examples for सत्वसन्धि. अत एव तत्र प्रोजेक्ट् मध्ये सत्वसन्धिः अस्ति चेत् मया किं दत्तम् इति अहं न स्मरामि। तत्र ऋत्वस्य सूत्रं, मुख्यतः ऋत्वस्य सूत्रम् एव प्रधानं भवति। अन्यानि सूत्राणि, सर्वाणि सूत्राणि वक्तव्यानि वा मया किं निर्दिष्टम् इति न स्मरामि। Practically it should be enough to give the sutra for rutva. That is the only thing which varies. And then shtutva or shtutva you can give it. You can give it as sattva sandhi followed by shtutva or shtutva. Okay. Tattu jnayate. What will be kasyam chit? कस्याञ्चित्, तत्र तु अनुस्वारः परसवर्णः भवति। मकारः अन्ते अस्ति चेत्, यथा काम् चित् इत्यस्ति चेत् तत्र काञ्चित् अनुस्वारः परसवर्णः भवति। नकारः अस्ति चेदेव सत्वसन्धिः भवति। मङ्गलं करोमि। ततः प्रश्नाः सन्ति चेत् प्रष्टुमर्हन्ति। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। उमा जयरामन्, प्रश्नः अस्ति वा? You have to unmute yourself if you have a question.
अस्ति वा अस्तु what is chhagah chhagah a goat I think it is the one which is usually given as bali in this one. Chhaga. So stabhah chhagah vastah chagalakah ajah a goat. Shravan or you have a question? न श्रूयते cannot hear you महोदय रूपसुधा भगिनी नमस्ते भगिनी हाँ விசர்ஜனீயஸ்ய சக என்கிற சூத்திரம் நம்ம இந்த ப்ராஜெக்ட் ஒர்க் பண்ணும்போது விசர்க சந்தி முழுக்கவே வர்றது அதுல வந்து எவ்ரி டைம் ஒவ்வொரு தடவையும் வந்து விசர்ஜனீயஸ்ய சக அப்ளை பண்ணிட்டு தான் நம்ம மத்த ரேபமோ லோபமோ நம்ம பண்ணணுமா அத மென்ஷன் பண்ணணும் सो न न न तत्र विसर्गस्य लोपः अथवा ऋत्वं यत्र भवति तत्र विसर्जनीयस्य सः इति न भवति so when we study அடுத்த விசர்க சந்தி படிக்கும் போது we will see what are the sutras for different kinds of visarga sandhi okay so for project kodekku you can just put it as visargasya utvam repah yes உங்களுக்கு ஒரு இது வாட்ஸ்அப்ல ஒரு இத அனுப்பினேன் பார்த்தேன் அதுல சம்ஸ்கிருதம் அது வர்க் பண்ணி அனுப்பிட்டேன் தெரியலையே உங்களுடைய வாட்ஸ்அப் நம்பருக்கு வந்து சம்ஸ்கிருதம் நீங்க ஹோம்வொர்க் கொடுத்திருந்தீங்க அதுல வரலையே எனக்கு புனः பிரேஷயட்டு ஓகே நான் பிரசன்னா தான் அனுப்ப சொன்னேன் அவன் உங்க நம்பருக்கு அனுப்பிச்சிருக்கான் மாதிரி இல்ல நான் செக் பண்ணேன் நான் மறுபடியும் அனுப்புறேன் சரி ஓகே இப்ப நான் சொல்றதுன்னா எப்படி உங்களுக்கு அந்த சூத்திரம் சொல்றதுன்னா எப்படி கான்டாக்ட் பண்ணணும் நீங்க சொல்லிருக்க மெசேஜ் இல்ல இமெயில் அனுப்புங்க நான் சொல்றேன் என்னைக்குன்னு நான் சொல்றேன் இந்த இது இப்ப நீங்க சொல்றீங்க ஃபர்ஸ்ட் கிளாஸ் ஆரம்பிக்கும் போது எனக்கு நீங்க இமெயில் இல்ல மெசேஜ் அனுப்புங்க நான் சொல்றேன் என்னைக்கு சொல்லணும்னு நான் சொல்றேன் தேங்க்யூ